नमो नमः। अस्यां संस्कृत ईपीजी पाठशालायां भवतां समेषां हार्दं स्वागतम्। अहं बिहारीलाल शर्मा, नवदेहलीस्थ श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य ज्योतिष विभागे आचार्योऽस्मि। अद्य वयं ज्योतिषशास्त्रस्योद्भवो विकासश्च इति विषयस्य उपविषयत्वेन ज्योतिषस्य विकासे जातकशास्त्रस्य महत्त्वम् इति विषयम् अवलम्ब्य पठिष्यामः। अस्य पाठ्यांशस्य कानिचित् पाठ्यांशतत्त्वानि वर्तन्ते। तानि च जातकशास्त्रस्य परिचयः, जातकशास्त्रस्य महत्त्वं, जातकशास्त्रस्य विकासः, जातकशास्त्रसम्बद्धानां ग्रन्थानां परिचयः। एतानि सन्ति अस्य पाठ्यांशस्य पाठ्यांशतत्त्वानि। विगत पाठ्यक्रमे अस्माभिः ज्योतिषशास्त्रस्य विकासे विशिष्ट ज्योतिर्विदां योगदानम् इति विषयम् अवलम्ब्य चर्चा विहिता। अधुना चरमे अस्मिन् पाठ्यांशे होराशास्त्र प्रभेदस्य जातकशास्त्रस्य विकासात्मकं विवेचनम् अत्र समुपस्थापयिष्यते। जातकशास्त्रस्य समुपयोगित्वादेव ज्योतिषस्य प्रचारः प्रसारश्च लोकेऽस्मिन् विशिष्टतया समभवत्। मानवः लोकेऽस्मिन् जन्म लभते। जन्मकालाद् आरभ्य मृत्युकालपर्यन्तं तस्य जीवने विविधाः शुभाः अशुभाः वा घटनाः विघटन्ते। याभिः सः अवश्यमेव प्रभावितो भवति। यतो हि दैवाधीनं जगत् सर्वम् इति, तथा ग्रहास्ते देवतांशकाः इति वचनात् सम्पूर्णम् अपि जगत् ग्रहाधीनम् अस्ति। वस्तुतः सूर्यरश्मि संयोगादेव सम्पूर्णं जगदिदं सञ्जातम्। अतो लोकेऽस्मिन् प्राप्तजन्मनां प्राणिनाम् उपरि सूर्यादिग्रहाणां रश्मिप्रभावो जायत एव। सूर्यादिग्रहाणां प्रकृत्यानुरूपा तस्यापि प्रकृतिः निश्चिता भवति। शुभग्रहाणां प्रभावेण स शुभत्वं वहति, अशुभग्रहाणां प्रभावेण स अशुभत्वं वहति। ग्रहाणां यादृशे योगे प्राणिनां जन्म भवति, तदनुरूप तस्य शुभाशुभफलनिर्धारणं भवति। अस्मिन् जगति मानवानां श्रेयो मार्गप्रदर्शकाः वेदाः सन्ति। वेदेषु निरूपित विषयान् अवलम्ब्य लोकोऽयं प्रवर्तते। वेदेषु प्रतिपादित तत्त्वानाम् उचित ज्ञानार्थं तदंगानां शिक्षा कल्प निरुक्त छंद व्याकरण ज्योतिषाख्यानाम् अध्ययनम् आवश्यकम् अस्ति। अतो भास्कराचार्येण सिद्धांत शिरोमणि ग्रंथे प्रतिपादितं यत् शब्दशास्त्रं मुखं ज्योतिषं चक्षुषि श्रोत्रमुक्तं निरुक्तं च कल्पः करौ या तु शिक्षास्य वेदस्य सा नासिका पादपदमद्वयं छंद आद्यै बुधैः। वेदपुरुषस्य मुखं शब्दशास्त्रं व्याकरणम् अस्ति। नेत्रे ज्योतिषशास्त्रम् अस्ति। कर्णौ निरुक्तमुच्यते। हस्तौ कल्पो अस्ति। वेदस्य नासिका शिक्षा अस्ति। पादौ छंदो वर्तते। वेदस्य नेत्ररूपं ज्योतिषशास्त्रं विना लोकस्यास्य श्रेयो मार्गः कथमपि न संभवति। वेदेषु प्रतिपादितानां विविधयागानां विधानार्थं कालविशिष्टस्य ज्ञानं ज्योतिषशास्त्रेण संभवति। ज्योतिषस्य लोकोपकारित्वरूपेण तत्प्रभेदस्य होरास्कन्धान्तर्गत जातकशास्त्रस्य महन् महत्त्वमस्ति। अतो जातकशास्त्रस्य पृथक् विषयरूपेण अध्ययनं कथं प्रारभत, तस्य च विकासः कथं सम्भवत्
तस्य च विकासः कथं समभवत् इति विषये जातक शास्त्र संबद्धानां विविध ग्रन्थानां साहाय्येन विवेचनमत्र क्रियते। प्रथमं तावत् जातक शास्त्रस्य स्वरूपम्। ज्योतिषाचार्यै होराशास्त्रं पंचदा विभक्तम्, यथा जातकं, ताजिकं, रमलं, प्रश्नः, स्वपनश्च। पंचस्वेतेषु जातकस्य प्राधान्यात् कदाचित् होराशास्त्रमेव जातकशास्त्ररूपेण प्रसिद्धिम् अवाप्नोत्। यतो हि जातक होरा भेदयोः अभेदं निरूपयन् कथयति कल्याणवर्मा। जातकमिति प्रसिद्धं यल्लोके तदिह कीर्तते होरा, अथवा दैव विमर्शन पर्यायः खल्वयं शब्दः। सारावल्याम् एतदुक्तम् अस्ति। अर्थात लोकेऽस्मिन् प्रसिद्धं जातक शास्त्रं यद्वर्तते तदेव होराशास्त्रम् अस्ति। अथवा होरेति शब्दः भाग्य विचारस्य पर्यायवाचित्वेन गृह्यते, यत्र जन्मकाल ग्रह नक्षत्र तिथि राश्यादीनाम् आधारेण फल विवेचनं भवति तज्जातकम् उच्यते। नभोगतानां पिण्डानां भूस्थैजनैः सह सम्बन्धः सहसा नैव ज्ञायते, किन्तु द्वयोर्मध्ये अविच्छेद्य सम्बन्धो भवति, उक्तं चास्ति। ग्रहै व्याप्तमिदं सर्वं त्रैलोक्यं सचराचरम्। ग्रहाणाम् अनुकूलता प्रतिकूलता वशात् तत्संबंधिनो जनस्यापि आनुकूल्यं प्रातिकूल्यं च विघटेते। आकाशे ये तारकाः दृश्यन्ते ते दूरतः समप्रकृतिकाः दृश्यन्ते, किन्तु तेषाम् आभ्यन्तरभागे महद् अन्तरम् अस्ति। केचन ज्योतिर्मन्तः, अपरे ज्योतिर्विहीनाः, केचन च चलमानाः, अपरे स्थिराः सन्ति। ये स्थिरत्वं वहन्ति ते नक्षत्र संज्ञया अभिधीयन्ते। ये च गतिमन्ताः ते ग्रह खेट खेचरेत्यादिभिः शब्दैः ज्ञायन्ते। पाराशर शास्त्रे उक्तमस्ति, आकाशे यानि दृश्यन्ते ज्योतिबिम्बान्यनेकशः तेषु नक्षत्र संज्ञानि ग्रह संज्ञानि कानिचित्। तानि नक्षत्र नामानि स्थिरस्थानानि यानि वै गच्छन्तो भानि गृह्णन्ति सततं ये तु खेचराः। पाराशर होराशास्त्रे प्रतिपादितमस्ति। यद्यपि संपूर्णमपि नभोमण्डलम् अखण्डमस्ति, तथापि ग्रहाणां स्थितेः अध्ययनाय ज्योतिषाचार्यै सप्तविंशतिभागेषु समस्तं ज्योतिश्चक्रं विभक्तं। केचन 28 भागेष्वपि विभक्तं कुर्वन्ति। प्रत्येकं भागः स्वप्रकृत्यनुसारं तदभिधानेन आहुताः। ते एव नक्षत्राणि उच्यन्ते। तानि निरयणमानेन उत्तराभाद्रपदाताः पूर्वाभाद्रपदापर्यन्तानि मन्यन्ते। सायनमानेन च शतभिषा नक्षत्रादारभ्य धनिष्ठापर्यन्तानि अभिधीयन्ते। प्रत्येक नक्षत्राणां 4 पादाः सन्ति। सर्वम् आहत्य 8,100 पादाः भवन्ति। 12 राशिषु समस्त पादानां विभाजने कृते सति प्रतिराशि 9 पादाः आगच्छन्ति। निरयणमानेन 12 राशयः मीनतः कुम्भपर्यन्ताः परिगण्यन्ते। सायनमानेन च कुम्भतो मकरपर्यन्ताः परिगण्यन्ते। जातकशास्त्रे नक्षत्रराशिग्रहाणां स्वस्ववर्णजातिलिङ्गान्यपि समुक्तानि सन्ति। तदाधारेणैव जातकस्य शुभाशुभग्रहफलत्वं निर्णीयते। जातक शब्दस्य अर्थः। जातकेति शब्दः जनि प्रादुर्भावे इति धातोः क्तप्रत्यये कनप्रत्यये च सति निष्पन्नः अस्ति। अस्य शब्दस्य अर्थः भवति गृहीत जन्मा प्राणी इति। कालान्तरे अस्य अर्थः नवजात शिशुरूपार्थे प्रयुक्तो अभवत्। गृहीत जन्मनः प्राणिनो जन्मकालाधारेण ग्रह नक्षत्र तिथि राश्यानुकूलं फल विवेचनं यत्र शास्त्रे क्रियते
तदेव जातक शास्त्रम उच्यते। जातक शास्त्रस्य महत्त्वं। जातक शास्त्रस्य महत्त्वं जातक ग्रन्थेषु बहुधा प्रतिपादितम् अस्ति। सारावली ग्रन्थे कल्याण वर्मा कथयति। अर्थार्जने सहायः पुरुषाणामाप्तर्णवे पोताः यात्रा समये जातकम् अपहाय नास्त्यपरः। धनार्जने जातक शास्त्रम साहाय्यं करोति। विपत्ति रूप समुद्रे पोत इव भवति। यात्रा काले उचित मंत्रणां प्रददाति। निजानि भाग्यान्यवगन्तुम् उच्चैरापतत्पयोराशिमपि प्रतुर्तुं द्रव्यं तथोपार्जयितुं जनानां होरां विना नान्य इहास्ति उपायः। जातक सारदीप्तः। सौभाग्यम अभिज्ञातुम आपत् समुद्र राशिम संतर्तुम द्रव्यार्जनं कर्तुं च जनाः अवश्यमेव जातक शास्त्रस्य अध्ययनं कुर्युः। नास्ति कश्चनान्य उपायः इति। वर्णावली या लिखिता विधात्रा ललाटपट्टे भुवि मानवानां होरादृशा निर्मलया यथावत् तादैव विनिर्णीयति नान्यः। उद्धृतं जातक सारदीप्तः। विधाता मानवानां ललाटे यल् लिखति तत् जातक शास्त्रज्ञ एव सम्यक्तया अधीत्य प्रकटीकरोति। अन्यः कर्तुं न शक्नोति इत्येतत्। या ब्रह्मणा विलिखिता नरभालपट्टे प्राग् जन्म कर्म सदसत्फलपाकषष्टिः होरा प्रकाशयति तामीह वर्णपक्तिं दीपो यथा निशि घटाधिकम् अंधकारे। पूर्वोपार्जितानां शुभाशुभ कर्म फलानां लेखनं ब्रह्मणा मानवस्य ललाटपट्टे क्रियते। जातक शास्त्रेण तत्फलमेव प्रकाश्यते। यथा तमसि स्थितं घटादिकं दीपकेन प्रकाश्यते। जातक शास्त्रस्य विकासः। लग्न ग्रहाधारेण फलादेश प्रक्रिया कदा प्रारब्धा इति ज्ञातुं न शक्यते, किंतु जन्म कालाधारेण राशि नक्षत्र ग्रहाणां स्थितिवशात् फलकथन प्रक्रिया अतीव प्राचीना अस्ति। वाजस्नेयी संहितायां नक्षत्रदर्शस्य गणकस्य च उल्लेखः संप्राप्यते। एवमेव छान्दोग्योपनिषदि नक्षत्रविद्यायाः उल्लेखः प्राप्यते। प्राचीन काले नक्षत्रविद्या विशिष्ट ज्ञान प्राप्तये अभिमता आसीत्, किंतु नक्षत्रविद्या द्वारा आजीविका संचालनं नितान्तमेव गर्हितम् आसीत्। मनुस्मृति ग्रन्थे नक्षत्रविद्यया आजीविका संचालको जनः अपाङ्क्तयो साहचर्य रहितो अभिमतः। यथोक्तं तत्र नोत्पात निमित्ताभ्यां न नक्षत्रांग विद्यया नानुशासनवादाभ्यां भिक्षां लिप्सेत् कर्हिचित्। उत्पातेन केनचित् कारणेन वा नक्षत्र विद्यया अनुशासनवादाभ्यां च आजीविकां न गृह्णीयादिति। अनेन एतन्नावगन्तव्यं यत् तदानीं नक्षत्र विद्या गर्हिता आसीत्, किंतु तदानीं नक्षत्र विद्या विशिष्ट ज्ञान प्राप्तये अभिमता आसीत्। नक्षत्र विद्याम् अधिकृत्य केवलं फलादेश कथनं निंदितम् आसीत्। वैखानस स्मार्त सूत्रे जन्म कर्म सांघातिक सामुदायिक वैनाशिक मानस नक्षत्राणां विवेचनं प्राप्यते। अनेन मनुष्यः षण् नक्षत्र संबंधी भवति। नरो यस्मिन् नक्षत्रे जन्म लभते तज्जन्म नक्षत्रम् उच्यते। जन्म नक्षत्रात् दशमं नक्षत्रं कर्म नक्षत्रम् उच्यते। जन्म नक्षत्रात् षोडशं सांघातिक नक्षत्रम् उच्यते। जन्म नक्षत्रात् अष्टादशं समुदाय नक्षत्रम् उच्यते। जन्म नक्षत्रात् त्रयोविंशतितमं वैनाशिकं नक्षत्रं भवति। जन्म नक्षत्रात् पंचविंशतितमं नक्षत्रं मानस नक्षत्रम् उच्यते। जन्म नक्षत्रे दुष्टे दुष्प्रभाविते वा सति मनुष्यो रोगी दरिद्रश्च भवति। कर्म नक्षत्रे दुष्टे सति कार्यहानिः जायते। सांघातिक नक्षत्रे दुष्टे सति कपट प्रवंचनादि कार्येषु प्रवृत्तिः भवति। सामुदायिक नक्षत्रे दुष्टे सति धन संपत्तेः क्षयो भवति।
वैनासिक नक्षत्रे दुष्टे सति अभीष्ट वस्तूनां विनाशो भवति। मानस नक्षत्रे दुष्टे सति मनोवैकलव्यं जायते। विष्णु धर्मोत्तर पुराणे विषयोऽयं शांति विधि पूर्वकं विनिर्दिष्टाः। तत्र उक्तमस्ति यत् षट्सु नक्षत्रेषु प्रभावितेषु सत्सु जातकस्य नाशो निश्चितो अस्ति। अत्र ज्ञातव्यं यत् कश्चित् भरणी नक्षत्रे जायते तदा तस्यादि नक्षत्रं जन्म नक्षत्रं वा भवति। पूर्वा फाल्गुनी कर्म नक्षत्रं भवति। अनुराधा सांघातिक नक्षत्रम उच्यते। मूलं समुदाय नक्षत्रम भवति। शतभिषा वैनासिक नक्षत्रम भवति। उत्तरा भाद्रपदा मानस नक्षत्रम भवति। यथा ज्योतिषस्य सिद्धांत स्कंधो मौलिकः अस्ति तथैव जातक स्कंधोऽपि मौलिकतां वहति। बृहज्जातकादि ग्रंथेषु बहवः प्राचीनाः जातक शास्त्र संबद्धाः ग्रंथाः उल्लिख्यन्ते। नारद कश्यप वशिष्ठ पराशर भृगु प्रभृतिभिः ऋषिभिः जातक शास्त्राणि प्रणीतानि इति मन्यते। अधुना अपि पराशर भृगु जैमिनि प्रणीताः कतिपय फलित ज्योतिष ग्रंथाः प्राप्यन्ते। ग्रंथानाम् एतेषां रचना शैली विषयाश्च नवीनाः प्रतिभान्ति। पौरुषेय ग्रंथेषु वराहमिहिरस्य बृहज्जातकं लघुजातकं योगयात्राचिति ग्रंथाः प्रसिद्धाः सन्ति। पृथु यशो विरचिता षट्पञ्चाशिका कल्याणवरं विरचिता सारावली केशवस्य जातक पद्धतिः वैद्यनाथ विरचिताः जातक पारिजातः ढुण्डिराज विरचितं जातकाभरणं जीवनाथ विरचितं भावकुतूहलं बलभद्र विरचितं होरारत्नं चेत्यादिकाः प्रसिद्धाः जातक शास्त्र संबद्धाः ग्रंथाः सन्ति। जातक शास्त्र विषयाः जातक शास्त्रे जातक संबद्धाः समयपि विषयाः आगच्छन्ति। राशि निरूपणं राशिषु विवेचनं ग्रहाणां त्रिकोणादि निरूपणं ग्रहाणां शतांश चक्र निरूपणं भाव निरूपणं ग्रह स्वरूप गुण विवेचनं ग्रहाणां वर्ण विशेष निरूपणं ग्रहाणां दृष्टि दिग्बल ऊर्ध्वादि दृष्टि मैत्री विवेचनं ग्रहाणां भावकारकत्वं चेति विषयाः मुख्य रूपेण अत्र विविच्यन्ते। वियोनि जन्म ज्ञान प्रकार निरूपणं निषेक गर्भधारण गर्भ संभव योगादीनां विचारः विविध योगानां निरूपणं ग्रहाणाम् अरिष्टत्वं जातकस्य मरण योगाः जाग्रताद्यवस्थाः आयुर्दाय निरूपणं जातक संबद्धानां विविध रोग योगानां निरूपणं राजयोगाः द्वयाधिक ग्रहाणां योगाः मान्द्यादि फलं ग्रहाणाम् अष्टक वर्ग फलं ग्रह स्थितिवशाद् भावानां शुभाशुभादि निरूपणं द्वादश भावेभ्यः तत्तद् विषय विचार विवेचनं महादशांतर दशा प्रत्यंतर दशा निरूपणं दशानां फल विवेचनं चेति विषयाः मुख्यत्वेन जातक शास्त्रे निरूप्यन्ते। उपर्युक्ताः विषयाः सामान्यत्वेन जातक शास्त्रे वर्ण्यन्ते। विशिष्ट विषयाणां परिचयात्मक उल्लेखः इदानीं क्रियते। राशि स्वरूप वर्णनम् मेषादि राशीनां स्वरूपस्य वर्णनं जातक शास्त्रस्य मुख्यो विषयो अस्ति। यतो हि ग्रहाणां गतिः राश्यानुकूला भवति। द्वादश राशिषु ग्रहाणाम् एव प्रकृत्यनुकूलं गमनं भवति। केचन ग्रहाः तीव्रेण गमनं कुर्वन्ति केचन च शनैः शनैः चलन्ति। स्वगमनानुसारमेव तेषां ग्रहाणां प्रभावफलकथनं क्रियते। राशीनां स्वरूपवर्णनात् प्राक् तेषां नामानि यथा मेषो वृषः मिथुनः कर्कः सिंहकुमारिकः तुलालिधनुषो नक्र कुम्भमीनास्ततः परम्। मेषः वृषः मिथुनः कर्कः सिंहः कन्या तुला वृश्चिकः धनुः मकरः कुम्भः मीनश्चैते द्वादश राशयः सन्ति। राशीनां स्वरूपस्य वर्णनं यथा कुम्भ कुम्भधरो नरो अथ मिथुनं वीणा गदा भृन्नरौ मीनो मीनयुगं धनुश्च सधनु पश्चाच्छरीरो हयः
एणास्यो मकरः प्रदीपसहिता कन्या च नौ संस्थिता शेषो राशिगणः स्वनाम सदृशो धत्ते तुलाभृत्तुलाम्। कुंभ राशि घटं धारयन् पुरुषो भवति। मिथुन राशि स्त्री पुरुषयोः वीणा गदाधारी युगलम् अस्ति। मीन राशि मत्स्य युगलम् भवति। धनु राशि धनुर्धारी मनुष्यो भवति। मकर राशि मृग सदृश मुख युक्तो अस्ति। कन्या राशि नौ स्थिता हस्ते प्रदीपं धरन्ती कन्या भवति। तुला राशि हस्ते तुलां धारयन् पुरुषो अस्ति। शेष राशिनां स्वरूपं स्वनाम तुल्यम् अस्ति। यथा मेष राशि मेष समान रूपाः। वृष राशि वृषाकाराः। कर्कट राशि कर्क समाः। जलचराः। सिंह राशि सिंहाकृतिको। वृश्चिक राशि वृश्चिकाकृतिको अस्ति। ग्रह स्वरूप वर्णनम। ग्रहाणां सम्यक् अवज्ञानं विना जातक शास्त्रे नास्ति काचन गतिः। अतस्तेषां संज्ञा स्वरूप वर्ण बलाबलत्व मैत्री ज्ञानम अवश्यमेव भवितव्यम्। सूर्यादि ग्रहाणां वर्ण स्वरूपं विविच्यते अत्र। रक्तश्यामो दिवाधीशो गौरगात्रो निशाकरः अत्युच्चांगो रक्तभौमो दूर्वाश्यामो बुधस्तथा। गौरगात्रो गुरुर्गेयः शुक्रः श्यामस्तथैव च कृष्णदेहो रविः पुत्रो ज्ञायते द्विजसत्तमा। सूर्य रक्तश्याम वर्णयोः मिश्र रूपको अस्ति। चंद्रमा गौरवर्णो वर्तते। उच्चांगवान् भौमः रक्तवर्णो अस्ति। बुधः दूर्वा इव श्यामवर्णो अस्ति। गुरुः गौरवर्णः शुक्रः श्यामवर्णः शनिः कृष्णवर्णश्च सन्ति। जातक शास्त्रे जन्म लग्न ज्ञानं लग्नानयनं भाव लग्नानयनं होरा लग्न साधनं घटी लग्न साधनं चेति आधार विषयाः सन्ति। यतः जन्म काले ग्रहाणां स्थिति ज्ञानाय काचन प्रक्रिया प्रारभ्यते। द्वादश भाव विचारः। द्वादश भावेषु ग्रहाणां स्थितिर्यादृशी भवति तथैव तेषां फलं प्राप्यते। प्रथमत्र अवधेयं यत् द्वादश भावाः के भवन्ति इति। जन्म लग्नानयनान्तरम् एका आयताकृति निर्मीयते। तत्र द्वादश संख्याकानि स्थानानि निर्धार्यन्ते। सैव कुण्डली उच्यते। कुण्डल्यां प्रथम भावः वपुस्थानं भवति। द्वितीयो भावः धनस्थानं भवति। तृतीय भावः सहजस्थानं भवति। चतुर्थ भावः सुखस्थानं भवति। पंचम भावः सुतादिस्थानं भवति। षष्ठ भावः शत्रुस्थानं। सप्तम भावः कलत्रस्थानं। अष्टम भावः मृत्युस्थानं आयुस्थानं वा। नवम भावः धर्म्यस्थानं भाग्यस्थानं वा। दशम भावः कर्मस्थानम्। एकादश भावः आयस्थानं। द्वादश भावः व्ययस्थानं च भवन्ति। एतेषु भावेषु ग्रहाणाम् आनुकूल्यं प्रातिकूल्यं वा विचार्य शुभाशुभ फलं कथ्यते। संक्षेपेणात्र रेखाचित्रं माध्यमेन वयं ज्ञातुं शक्नुमः। संख्या भी अस्मिन् रेखाचित्रे भावाः अनुज्ञेयाः। भावेषु विविध योग निरूपणम्। द्वादश भावेषु ग्रहाणां स्थित्यनुसारं विविध योगाः जायन्ते। तेषां योगानां तदनुकूलं फलं भवति। जातक शास्त्रे योग विषय की चर्चा विस्तरेण उपलभ्यते। बृहत्पाराशर होरा शास्त्रे गजकेसरी अमला शुभाशु पर्वत काहल चामर शंख मृदंग श्रीनाथ शारद मत्स्य कूर्म खड्ग लक्ष्मी कुसुम पारिजात कलानिधि लग्नाधि चंद्राधि सुनफा अनफा दुर्धरा केमद्रुम वेशी वासी उभयचरी योगेत्याख्याः योगाः फलसहिताः विवर्णिताः सन्ति।
जातक पारिजात ग्रंथे राजयोग निरूपणं विशिष्ट रूपेण कृतमस्ति। तिङ्मात्रं यथा कन्यामीनन्द्रियुगं गोहरिधनुः कुम्भस्थितैः खेचरैः सेनामत्तमतङ्गवाजि विपुलो राजा यशस्वी भवेत् तौलिच्छागवृषावसान गृहगैः जातोऽखिलक्षमा पतिर्गोचापान्त्यकेन्द्रगैः पृथुयशाः पृथ्वीश्वरो जायते। अर्थात कन्या मीन मिथुन वृष सिंह धनु कुंभ राशिषु सर्वे ग्रहा तिष्ठन्ति चेत् जातकः सेना हस्ति अश्वै युक्तो यशस्वी राजा भवति। तुला मेष वृष मीन राशिषु सर्वे ग्रहा तिष्ठन्ति चेत् तर्हि जातकः अखिल भूमण्डलस्य स्वामी भवति। यस्य जन्मकाले वृष धनु मीन राशिषु सर्वे ग्रहाः स्थिताः स्युः केन्द्रे वा स्थिताः स्युश्चेत् स जातकः नृपो भवति। कन्या मेष तुला मृगेन्द्र घटगै जातो महीपालको दुश्चिक्य प्रतिभा रसातलगतैर्बह्वर्थ देशाधिपः खेटा विक्रम बंधुपुत्र गृहगा द्वौ वित्तधर्मस्थितौ शेषौ लग्नकलत्राशि सहितौ राजा भवेद्धार्मिकः। यस्य जन्मकाले सर्वे ग्रहाः कन्या मेष तुला सिंह कुंभ राशिषु स्थिताः स्युः स जातकः राजा भवति। यस्य जन्मकाले तृतीय चतुर्थ पंचम भावेषु सर्वे ग्रहाः स्युः स जातकः धन राज्य परिपूर्णो भवति। यस्य जातकस्य जन्मकाले त्रयो ग्रहाः तृतीय चतुर्थ पंचम भावेषु स्युः द्वौ ग्रहौ द्वितीय नवम भावेषु स्याताम् द्वौ ग्रहौ च लग्न भावे सप्तम भावे वा स्याताम् स जातकः धार्मिक राजा भवति। इत्थं विशिष्ट जातक ग्रंथेषु विविध योगानां विस्तृतं वैशिष्ट्य पूर्णं च विवरणं प्राप्यते। दशा निरूपणम् जातक शास्त्रेषु दशा निरूपणं मुख्यतमो विषयो अस्ति। द्वादश भावानां कालचक्र दशा निरूपणं दशानुसारं तत्फल विवेचनं च फलित ज्योतिषस्य अपरिहार्य भागो अस्ति। चक्र दशा फलस्य विवेचनं जातक पारिजात ग्रंथे विशिष्टतया कृतमस्ति। यथा लग्न चक्र दशा काले देहारोग्यं महत्सुखं कीर्तिभूषण राज्यार्थं सुतदाराम्बरायितम्। लग्नस्य चक्र दशा काले शरीरस्य आरोग्यं प्राप्यते महत्सुखं कीर्तिः भूषणं राज्यम् अर्थः पुत्रः स्त्री वस्त्राणि चेत्यादिकानि वस्तूनि प्राप्यन्ते। लग्नभावः शुभक्षेत्रे भवति तदा शुभफलानि प्राप्यन्ते। पापक्षेत्र संबद्धो भवति तदा अशुभफलानि प्राप्यन्ते। इत्थमेव शुभाशुभ ग्रह युक्ते सति तदनुसारं फलं प्राप्यते। इत्थं द्वादश भावानां दशा चक्र निरूपणं विशिष्टतया कृतमस्ति। जातक शास्त्र संबद्धाः केचन विशिष्ट ग्रंथाः। जातक शास्त्रे अनेके विशिष्टाः ग्रंथाः विरचिताः। येषाम् आधारेणैव शास्त्रमेतत् लोके सुतरां प्रथितम्। केषाञ्चन ग्रन्थानां परिचयः विषय विशिष्टत्वं च प्रतिपाद्यते। बृहज्जातकम् ज्योतिषशास्त्रम् अन्य शास्त्राणि इव प्रवचन व्याख्यान संक्षेप क्रमेण प्रसृतम्। वराहमिहिराचार्यः अभिधत्ते यथा भूयोभिः पटुबुद्धिभिः पटुधियां होराफलज्ञप्तये शब्दन्याय समन्वितेषु बहुशः शास्त्रेषु दृष्टेष्वपि होरातन्त्रमहार्णव प्रतरणे भग्नोद्यमानामहं स्वल्पं वृत्तिविचित्रमर्थबहुलं शास्त्रप्लवं प्रारभे। श्लोकस्यास्य तात्पर्यो अस्ति यद्यपि अनेकैः चतुर्बुद्धिविद्वद्भिः प्रतिपादिताः व्याकरण न्याय शास्त्र समन्विताः जातक विषयकाः ग्रन्थाः अस्माभिः बहुशः दृष्टाः, तथापि जातक शास्त्र रूप महासमुद्रस्य प्रतरणे
भग्नोद्यमानां विनष्टोत्साहानां तीक्ष्ण बुद्धिमतां जनानां जातक शास्त्रस्य सम्यक् ज्ञानार्थं लघुरूपं विविध वृत्तैः चमत्कृतम् अर्थबाहुल्य परिपूर्णं बृहज्जातक रूपां तरिणीम् अहं विरचयामि। अनेनात्र विज्ञातुं शक्यते यत् जातक शास्त्रे पौरुषेय ग्रन्थेषु बृहज्जातकमिति ग्रन्थः प्रथमः। अस्मिन् ग्रन्थे 28 संख्याकाः अध्यायाः सन्ति। ग्रन्थेऽस्मिन् निरूपितानां विषयाणाम् उल्लेखः उपसंहाराध्याये कृतो अस्ति। यथा राशि प्रभेदो ग्रहयोनिभेदो वियोनिजन्मात् निषेक कालः जन्मात् सद्यो मरणं तथायुर्दशा विपाको अष्टवर्गसंज्ञः कर्मा जीवो राजयोगाः खयोगाश्चन्द्रायोगा द्विग्रहाद्याश्च योगाः प्रव्रज्याथो राशिशीलानि दृष्टिर्भावस्तस्मादथाश्रयोऽप्रकीर्णाः नेष्टा योगा जातकं कामिनीनां निर्याणं स्यान्नष्टजन्मद्रिकाणः अध्यायानां 20 पञ्चयुक्ता जन्मन्येतत् यात्रिकं चाभिधास्ये प्रश्नास्तिथिर्भं दिवसः क्षणश्च चन्द्रो विलग्नं त्वत्लग्नभेदः शुद्धिर्ग्रहाणामथ चापवादो विमिश्रकाख्यं तनुवेपनं च अन्तःपुरं गुह्यकपूजनं स्यात् स्वप्नं ततः स्नानविधि प्रदिष्टः यज्ञो ग्रहाणामथ निर्गमश्च क्रमाच्च दिष्टः शकुनोपदेशाः विवाहकालाः करणं ग्रहाणां प्रोक्तं पृथक् तद्विपुलाश्च शाखाः स्कन्धैस्त्रिभिर्ज्योतिषसङ्ग्रहोऽयं मया कृतो वेदविदां हिताय। ग्रन्थेऽस्मिन् विवेचिताः विषयाः उपरि लिखितेषु श्लोकेषु समागताः। सारल्यं काव्यात्मकत्वं च ग्रन्थस्यास्य वैशिष्ट्यमस्ति। नैके टीकाग्रन्थाः रचिताः अस्य ग्रन्थस्य। भट्टोत्पलस्य विवृत्तिनाम्नी टीका प्रसिद्धा अस्ति। लघुजातकम् लघुजातकम् इति ग्रन्थः ब्राह्ममिहिरेणैव विरचितो अस्ति। ग्रन्थोऽयं बृहज्जातकग्रन्थस्य लघुरूपो अस्ति। तत्रैव आचार्येण उक्तमस्ति होराशास्त्रं वृत्तिर्मया निबद्धं निरीक्ष्य शास्त्राणि यत्तस्याप्यार्याभिः सारम् अहं सम्प्रवक्ष्यामि। मया वराहमिहिरेण शास्त्राणि पूर्वोक्तानि ग्रन्थविशिष्टानि सम्यक्तया निरीक्ष्य वृत्तैः छन्दोभिः निबद्धं यत् होराशास्त्रं निर्मितं तस्य ग्रन्थस्य साररूपम् आर्यछन्दोभिः अहं प्रवक्ष्यामि। ग्रन्थस्यास्य प्रयोजनम् उक्तम् अस्ति यदुपचितमन्यजन्मनि शुभाशुभं तस्य कर्मणः पक्तिं व्यञ्जयति शास्त्रमेतत् तमसि द्रव्याणि दीप इव। अन्य जन्मनि यत् शुभाशुभं कर्म उपचितं तस्य कर्मणः पक्तिम् एतत् जातक शास्त्रं व्यञ्जयति यथा दीपः तमसि द्रव्याणि दर्शयति। ग्रन्थेऽस्मिन् विवेचित विषयाः सन्ति राशिप्रभेदः ग्रहभेदः ग्रहमैत्री विवेकः ग्रहाणां स्वरूपं गर्भाधानादि निरूपणम् अरिष्टविवेचनम् अरिष्टभङ्गः आयुर्दाय विवेचनं दशान्तरदशा निरूपणम् अष्टकवर्ग निरूपणं स्त्री जातकं चेति मुख्या विषयाः सन्ति। जातक पारिजातः जातक पारिजात इति ग्रन्थः वैद्यनाथेन विरचितो अस्ति। अयं ग्रन्थः अन्वर्थनामा अस्ति यतो हि ग्रन्थे अस्मिन् समयेऽपि जातक सम्बद्धाः विषयाः सङ्गृहीताः सन्ति। ग्रन्थे अस्मिन् विवेचित विषयाः सन्ति राशिशील ग्रहशील स्थान स्वभाव आकृति आधान कालारिष्ट आयुर्दाय जातक भंग राजयोग अष्टक वर्ग भाव फल नारी जातक आदयः इति। जातकाभरणम् जातकाभरणम् इति ग्रन्थः ढुण्डिराजेन प्रणीतो अस्ति। अस्मिन् ग्रन्थे सम्पूर्णोऽपि जातक विषयः क्रमानुसारम् उपस्थापितः। फलादेष्ट्रीणां कृते अयं प्रियतमो ग्रन्थो अस्ति। ग्रन्थे अस्मिन् संवत्सरादीनां फलं ग्रहाणां स्वरूपं भावविचारः
अरिष्ट विवेचनम, गोचर फल निरूपणम, स्त्री जातकम चेत्यादयाः मुख्याः विषयाः क्रमानुसारं निरूपिताः सन्ति। ग्रन्थेऽस्मिन् सारल्यं स्पष्टत्वञ्च वर्तेते। अनेनैव ग्रन्थस्यास्य सर्वसाधारणोपयोगित्वं सिद्धि भवति। जातकालङ्कारः। जातकालङ्कार इति ग्रन्थः गणेशदैवज्ञेन प्रणीतो अस्ति। अस्मिन् षट् संख्याकाः अध्यायाः सन्ति। निरूपित विषयाः यथा संज्ञा, भाव, योग, विषकन्या, आयुर्दाय, व्यत्ययस्थ, भाव, फलाख्या इति ग्रन्थेऽस्मिन् काव्यात्मकत्वमस्ति। अतः सुष्ठुरूपेण पठ्यते। एतान् ग्रन्थान् अतिरिच्य अन्येऽपि प्रसिद्धाः ग्रन्थाः सन्ति, येषां वैशिष्ट्यपूर्णयोगदानेन जातकशास्त्रं परिपूर्णतां वहति। इत्थं पाठ्यांशे अस्मिन् अस्माभिः जातकशास्त्रस्य विकासक्रमः सम्यक्तया विवेचितः। अधीतश्च अस्माभिः जातकशास्त्रस्य परिचय प्रदान पूर्वकं जातक शब्दस्य निष्पत्तिः कथं भवति, जातकशास्त्रस्य विकासक्रमे अस्माकं प्राचीनाचार्याणां या भूमिका वर्तते, तस्याः भूमिकायाः अध्ययनम् अस्माभिः कृतम्। अतः ज्योतिषशास्त्रस्योद्भवो विकासश्च इत्यस्मिन् विषये प्राचीन कालादारभ्य आधुनिक काल पर्यन्तं यो हि विकासः अभवत्, सः अस्माभिः अधीतः। ज्ञातवन्तो वयं ज्योतिषशास्त्रस्य उद्भव विकास विषये। अतः एतदुक्त्वा अहं विरमामि। नमस्कारः, धन्यवादः।